नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हैं तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यानों का आप श्रवण कर सकें, सुन सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को अधिक से अधिक आप शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। प्रातः स्मरणीय परम पूज्य गुरुजी का संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूँ। आइए गुरुजी के श्रीमुख से ग्रंथ का पंक्तिशः अध्ययन करें। धन्यवाद। स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। सर्वेभ्यो नमो नमः। प्रतिभाग्रन्थः कश्चिदवशिष्टः, अवशिष्टांशं पूरयामि। ह्यः पाठवेलायां विच्छेदो जातः, तत्समनन्तरमेव पुनः मया अपलोड् कृतमासीत्। तत् सम्यक् जातं वा न वा इति न ज्ञायते। अतः प्रथमे पर्याये यत्र अवरोधः तथा आरभ्य पुनः एकवारं संक्षेपेण कथयामि। ह्यः किमुक्तं? प्रतिभा यदा कारणं काव्यञ्च कार्यं तदा कार्यकारणभावः कीदृशः? प्रतिभात्वेन काव्यत्वेन कार्यकारणभावः इत्युक्तं। कारणतावच्छेदकं प्रतिभात्वं, कार्यतावच्छेदकं काव्यत्वम् इति। यदा काव्ये चातुर्विध्यम् अङ्गीकृतम्, उत्तमोत्तमकाव्यम्, उत्तमकाव्यं, मध्यमकाव्यम्, अधमकाव्यम् इति, तर्हि एकविधैव प्रतिभया चतुर्विधानामपि काव्यानाम् उत्पत्तिः इति कथं वक्तुं शक्यते? या प्रतिभा उत्तमोत्तमकाव्यं प्रयोजयति सा एव प्रतिभा मध्यम अधमकाव्यमपि प्रयोजयति इति वक्तुं न युक्तम् इति मन्वानः ग्रन्थकारः। प्रथमतः प्रतिभात्वेन काव्यत्वेन कार्यकारणभावम् उक्त्वा अनन्तरं पुनः कार्यकारणभावत् चातुर्विध्यं वदति। उत्तमोत्तमकाव्यं प्रति विलक्षणप्रतिभाहेतुः, उत्तमकाव्यं प्रति तद्विलक्षणा प्रतिभाहेतुः, मध्यमकाव्यं प्रति पुनः विलक्षणैव प्रतिभाहेतुः, अधमकाव्यं प्रति च विलक्षणा प्रतिभाहेतुः इति उत्तमोत्तमकाव्यत्वं यदि कार्यतावच्छेदकं तर्हि कारणतावच्छेदकं न केवलं प्रतिभात्वं किन्तु विलक्षणप्रतिभागतं वैलक्षण्यं वैजात्यं। तथैव उत्तमकाव्यं प्रति कारणीभूता या प्रतिभा, तत्र कारणतावच्छेदकं किं, केन रूपेण प्रतिभा उत्तमकाव्यं प्रतिभा जनयति? प्रतिभात्वेन रूपेण न जनयति, किन्तु विलक्षणप्रतिभात्वेन जनयति इति कृत्वा तत्रापि कारणतावच्छेदकं विलक्षणप्रतिभागतं वैलक्षण्यं वैजात्यमेव। इत्थं मध्यमकाव्यनिरूपितकारणतावच्छेदकम् अपि वैलक्षण्यम्, अधमकाव्यनिरूपितकारणतावच्छेदकमपि वैलक्षण्यमेव वैजात्यमेव इति तत्र चत्वारि वैजात्यानि उक्तानि ग्रन्थकारेण। तत्र उत्तमोत्तमकाव्यं प्रति, उत्तमकाव्यं प्रति, मध्यमकाव्यं प्रति, अधमकाव्यं प्रति च विलक्षणप्रतिभात्वेनैव हेतुता इति चत्वारः कार्यकारणभावाः कल्पिताः। सामान्यतः प्रतिभात्वेन काव्यत्वेन कार्यकारणभावस्तु अस्त्येव। तदुक्तं ग्रन्थकारैः। प्रतिभात्वञ्च कवितायाः कारणतावच्छेदकं, प्रतिभागतवैलक्षण्यमेव वा विलक्षणकाव्यं प्रति इति नात्रापि सः, अत्रापि सः नास्ति। सः नाम व्यभिचारः। प्रतिभा तु अस्ति, कश्चित् शब्दकविः भवति, यमकादि अलङ्कार प्रचुरानि एव काव्यानि कर्तुं पारयति, प्रतिभा वर्तते, तेन रसस्यन्ति काव्यं रचयितुं न शक्यते। तर्हि प्रतिभात्वेन उत्तमोत्तमकाव्यत्वेन कार्यकारणभावः वक्तुं न शक्यते। तत्र प्रतिभा वर्तते परन्तु उत्तमोत्तमकाव्यं न जातम् इति व्यभिचारः स्यात्। अतः तत्र व्यभिचारवारणाय
विजातीयप्रतिभात्वेन वैजात्यविशिष्टप्रतिभात्वेन उत्तमोत्तमकाव्यत्वेन इत्येव कार्यकारणभावः कल्पनीयः इति वदति। इतः परं व्युत्पत्त्यभ्यासाभ्यां प्रतिभा जन्यते इत्युक्तं। व्युत्पत्त्यभ्यासौ कारणं प्रतिभा च कार्यम् इत्युक्तम्। अत्र अयं प्रश्नः कश्चित् कविबुभूषुः महान्तं प्रयत्नम् अपि दधाति, व्युत्पत्तिं सम्पादयति, बहुधा च प्रयस्यति, तथापि प्रतिभा तस्य न जायते। अतः सतोरपि व्युत्पत्त्यभ्यासयोः कस्यचित् प्रतिभोत्पत्तिर्न दृष्टा। अतः व्युत्पत्त्यभ्यासौ स्तः प्रतिभा नोत्पन्ना, कारणमस्ति कार्योत्पत्तिर्नास्ति इति व्यभिचारः स्यात् इति व्यभिचारस्य आशंका। कारणसत्त्वेपि कार्यानुत्पादः इति अन्वयव्यभिचारः। तम् अन्वयव्यभिचारं परिहरति इदानीं ग्रन्थकारः। द्वेधा परिहारः अत्र उच्यते। केवलव्युत्पत्त्यभ्यासयोः कारणता नास्ति। अत्रापि कारणतावच्छेदकं न व्युत्पत्तित्वम् अभ्यासत्वं व्युत्पत्त्यभ्यास वा, किन्तु कारणतावच्छेदकं वैजात्यमेव इति वदति। विलक्षणव्युत्पत्त्यभ्यासौ एव प्रतिभाजनकौ, न केवलव्युत्पत्त्यभ्यासौ। अतः यः तावत् बहुधा परिश्रम्य अपि व्युत्पत्तिमान् अभ्यासवान् अपि प्रतिभोत्पत्तिं न साधयति, प्रतिभां न विन्दति, तत्र विलक्षणव्युत्पत्त्यभ्यासौ न जातौ, तेन विलक्षणव्युत्पत्त्यभ्यासौ न स्वीकृतौ इत्येव वक्तव्यम्। अतः सतोरपि व्युत्पत्त्यभ्यासयोः विलक्षणव्युत्पत्त्यभ्यासौ तु न स्तः इति कृत्वा तत्र कारणतावच्छेदकविशिष्टं कारणं नास्ति। कारणतावच्छेदकं वैलक्षण्यं, वैलक्षण्यविशिष्टव्युत्पत्त्यभ्यासौ न स्तः इति कृत्वा कारणतावच्छेदकविशिष्टं कारणं नास्ति, कार्यमपि नास्ति, प्रतिभा अपि नास्ति इति न इदानीम् अन्वयव्यभिचारः। तत्र तदेव लक्षणं ग्रन्थकृता उच्यते। न च सतोरपि व्युत्पत्त्यभ्यासयोः यत्र न प्रतिभोत्पत्तिः, व्युत्पत्त्यभ्यासौ स्तः प्रतिभोत्पत्तिस्तु न इति अन्वयव्यभिचारः। तत्र अन्वयव्यभिचारः इति वाच्यं, तत्र अन्वयव्यभिचारसंशङ्का न करणीया। कुतः? तत्र तयोः तादृशवैलक्षण्ये मानाभावात्, तत्र तस्मिन् कवौ तयोः व्युत्पत्त्यभ्यासयोः, प्रतिभायाः अजनकयोः व्युत्पत्त्यभ्यासयोः वैलक्षण्यं, कारणतावच्छेदकीभूतं यद्वैलक्षण्यं तद् अस्ति इत्यत्र प्रमाणं नास्ति। कार्यद्वारा एव, कार्यं दृष्ट्वा एव कारणं कल्प्यते, अत्र प्रतिभा नास्ति इत्यतः तत्र विद्यमानयोः व्युत्पत्त्यभ्यासयोः अपि वैलक्षण्यं नास्ति इति कल्प्यते। तत्र तयोः वैलक्षण्ये मानाभावेन कारणतावच्छेदक अनवच्छिन्नत्वात्, तयोः व्युत्पत्त्यभ्यासयोः कारणतावच्छेदक अविशिष्टत्वात्, तत् कारणतावच्छेदक अनाक्रान्तत्वात् वैलक्षण्याभावात् इत्यर्थः। इति इदम् एकं समाधानम्। इदानीं द्वितीयं समाधानम् उच्यते। वैलक्षण्यं किं रूपम् इति प्रश्नः। अतः द्वितीयसमाधानस्य अवतारिका द्वेधा मर्मप्रकाशकारैः अपरथा अवतारिका दीयते, रसचन्द्रिकाकारैः इतरथैव अवतारिका दीयते। ताम् इदानीम् अवतारिकां पश्यामः। यदि वैलक्षण्यविशिष्ट कारणतावच्छेदकीभूतं यद् वैलक्षण्यं तद्विशिष्टयोः व्युत्पत्त्यभ्यासयोः अभावेन, कारणतावच्छेदकविशिष्टकारणस्य अभावेन प्रतिभा न जायते इति उक्तं समीचीनम्, अत्र कोऽपि दोषः नास्ति। पुनः द्वितीयं समाधानं कुतः उच्यते इत्यत्र उच्यते। श्रूयताम्। इदं वैलक्षण्यं किं रूपम्?
यदि इदं वैलक्षण्यं जातिरूपं तत्र चिन्ता नास्ति, द्वितीयं समाधानं न देयं। तत्र विवादः, तत्र पक्षद्वयम्। इदं न जाति किन्तु अखण्डोपाधिरिति पक्षेपि चिन्ता नास्ति। सखण्डोपाधिः इति पक्षे तस्य विवरणं कर्तव्यं। व्युत्पत्त्यभ्यासगतं वैलक्षण्यं किं रूपम् इति। व्युत्पत्त्यभ्यासगतं वैलक्षण्यं यदि प्रतिभा अव्यवहितपूर्वत्वरूपं, यादृशी प्रतिभा व्युत्पत्त्यभ्यासाभ्यां जन्यते तादृश प्रतिभा अव्यवहितपूर्वत्वरूपं यदि व्युत्पत्त्यभ्यासगतं वैलक्षण्यं, तर्हि वैलक्षण्यस्य निर्वचनं जातम्। इदं वैलक्षण्यं किं रूपं? प्रतिभा अव्यवहितपूर्वत्वरूपम्। इदं सम्यक् गृह्यताम्। वैलक्षण्यं प्रतिभा अव्यवहितपूर्वत्वरूपम् इति यदा उच्यते वैलक्षण्यस्य सखण्डोपाधित्वपक्षे, तदा प्रतिभा तावत् कार्यं, कारणतावच्छेदकं वैलक्षण्यं किं रूपं? प्रतिभा अव्यवहितपूर्वत्वरूपं। तथा कारणतावच्छेदकशरीरे कारणतावच्छेदकं किं? वैलक्षण्यं। तच्च किं? प्रतिभा अव्यवहितपूर्वत्वं। प्रतिभा अव्यवहितपूर्वत्वम् इति यत् कारणतावच्छेदकं, तदेव कारणतावच्छेदकशरीरं। तत्र कार्यस्य प्रवेशः, कारणतावच्छेदकशरीरे कार्यस्य प्रवेशः इति दोषः। कारणतावच्छेदकशरीरे कार्यप्रवेशे को दोषः इति स्पष्टम्। इदं कार्यम् अनन्तरं जायते, कारणतावच्छेदकशरीरे पूर्वमेव कार्यं प्रविष्टं न भवति। अतः वैलक्षण्यस्य प्रतिभा अव्यवहितपूर्वत्वपक्षे कारणतावच्छेदकशरीरे कार्यस्य प्रवेशात् दोषः स्यात् इति मत्वा द्वितीयं समाधानम् उच्यते इति रसचन्द्रिकाकाराणाम् अवतारिका। मर्मप्रकाशकारैस्तु अपरथैव अवतारिका दीयते। तैः उच्यते किमिदं वैलक्षण्यम्? इदं वैलक्षण्यं यदि अदृष्ट असहकृतत्वरूपं, व्युत्पत्त्यभ्यासाभ्यां प्रतिभा जायते, विलक्षणव्युत्पत्त्यभ्यासाभ्यां विलक्षण अदृष्टेन प्रतिभा जायते। तत्र अदृष्टगतं वैलक्षण्यं व्युत्पत्त्यभ्यास असहकृतत्वरूपं, व्युत्पत्त्यभ्यासगतं च वैलक्षण्यम् अदृष्ट असहकृतत्वरूपम् इति। इदानीं वैलक्षण्यं किं? व्युत्पत्त्यभ्यासगतं वैलक्षण्यं किं रूपं सञ्जातं मर्मप्रकाशकारमते? तच्च वैलक्षण्यम् अदृष्ट असहकृतत्वरूपम् इति एतैः उच्यते। यदि अदृष्ट असहकृतत्वरूपं वैलक्षण्यम् उच्यते, तत्र प्रतिभाजनकयोः अपि व्युत्पत्त्यभ्यासयोः अदृष्ट असहकृतत्वं वर्तते एव। प्रतिभा अजनकयोः अपि व्युत्पत्त्यभ्यासयोः अदृष्ट असहकारः विद्यते एव। उभयत्रापि अदृष्ट असहकृतत्वं वर्तते एव। तर्हि अनेन वैलक्षण्याङ्गीकारेण किं प्रयोजनम्? अतः व्युत्पत्त्यभ्यासगतं वैलक्षण्यं कारणतावच्छेदकम् इति उच्यते चेत् कारणतावच्छेदकम् अदृष्ट असहकृतत्वम्, अदृष्ट असहकृतत्वविशिष्टाभ्यां व्युत्पत्त्यभ्यासाभ्यां प्रतिभा जायते इति उच्यमाने अन्वयव्यभिचारस्य परिहारः न भवति। यतः प्रतिभा अजनकयोः अपि व्युत्पत्त्यभ्यासयोः अदृष्ट असहकृतत्वं वर्तते। कारणतावच्छेदकीभूतं यत् वैलक्षण्यम् अदृष्ट असहकृतत्वरूपं तद्विशिष्टौ व्युत्पत्त्यभ्यासौ स्तः, परन्तु प्रतिभा न जाता इति अन्वयव्यभिचारः। अतः अदृष्ट असहकृतत्वस्य वैलक्षण्य शरीरत्वे, वैलक्षण्यस्वरूपत्वे अन्वयव्यभिचारदोषवारणं न भवति इति कृत्वा द्वितीयं समाधानं ग्रन्थकारेण उच्यते इति मर्मप्रकाशकाराणां समाधानं। रसचन्द्रिकाकाराणां समाधानमेव हृद्यतरम् इति भाति। द्वितीयं समाधानं किं तर्हि? यत्र व्युत्पत्त्यभ्यासौ स्तः तत्र काव्यं प्रतिभा नोत्पन्ना। कुतो नोत्पन्ना? तत्र प्रतिबन्धकं पापम् अङ्गीक्रियते। पापविशेषस्य प्रतिबन्धकत्वं कल्प्यते तत्र।
अतः प्रतिबन्धकसत्त्वात् तत्र व्युत्पत्त्यभ्यासाभ्यां प्रतिभा न जायते। यद्यपि कारणम् अस्ति, व्युत्पत्त्यभ्यासौ कारणं, परन्तु यावत् कार्यं प्रति, कार्यसामान्यं प्रति प्रतिबन्धकाभावस्य कारणत्वम् अङ्गीक्रियते सर्वैरपि दार्शनिकैः। तत्र कार्यत्वावच्छिन्नकार्यता निरूपितकारणता वर्तते प्रतिबन्धकाभावे। सर्वं कार्यं प्रति प्रतिबन्धकाभावः कारणं भवति इति अङ्गीकरणीयम्। तथा च अत्रापि प्रतिबन्धके सति प्रतिबन्धकाभावः न स्यात्। अभावप्रतियोगिनोः परस्परविरोधेन यत्र प्रतिबन्धकं तत्र प्रतिबन्धकाभावः न भवति। अत्र पापविशेषरूपस्य प्रतिबन्धकस्य सत्त्वात् प्रतिबन्धकाभावो नास्ति, इत्थं कारणं नास्ति, प्रतिबन्धकाभावरूपं कारणं नास्ति। अतः प्रतिबन्धकाभावरूपकारणाभावात् व्युत्पत्त्यभ्यासयोः सतोरपि प्रतिभोत्पत्तिर्न जायते इति समाधानम्। इदानीं प्रष्टुं शक्यते, अयि भोः भवता तावत् पूर्वं प्रतिबन्धक अदृष्टकल्पनावेलायाम् अदृष्टद्वयकल्पनेन गौरवम् इति उक्तम्। इदानीं प्रतिबन्धकाभावस्य कारणत्वकल्पनेन तव मते गौरवं नास्ति वा इति आशंका स्यात्। तत्र समाधानमुच्यते, नैव नैव, प्रतिबन्धकाभावस्य कारणता मया नूतनतया न कल्प्यते। प्रतिबन्धकाभावस्य कारणता सिद्धा सर्वत्रैव, सर्वेष्वपि कार्येषु प्रतिबन्धकाभावस्य कारणता क्लिप्ता वर्तते, मया कल्पनीया नास्ति। अतः मया अकल्पितत्वेन तत्र मन्मते गौरवं न भवति इति वदति। पापविशेषस्य तत्र प्रतिबन्धकत्वकल्पनाद्वा न दोषः, अन्वयव्यभिचारो न इति अर्थः। दोषः अत्र अन्वयव्यभिचारमेव दोषशब्देन परामृशति ग्रन्थकारः। प्रतिबन्धकाभावस्य च कारणता, प्रतिबन्धकाभावस्य कारणता त्वया अङ्गीकृता, अतः गौरवम् इति वक्तुं न शक्यते। कुतः? समुदितशक्त्यादित्रयहेतुतावादिनः शक्तिमात्रहेतुतावादिनश्च अविशिष्टा। अत्र प्रकरणात् समुदिततृतीयकारणतावादी शक्तिमात्रहेतुतावादी इति उक्तं। कार्यकारणभावं ये ये अङ्गीकुर्वन्ति तेषां सर्वेषामपि मते प्रतिबन्धकाभावस्य कारणता अङ्गीक्रियते। अत्र दृष्टान्तः प्रदर्श्यते, कथं प्रतिबन्धकं कथं कार्यं करोति इति। प्रतिवादिना मन्त्रादिभिः कृते कतिपयदिवसव्यापिनी वाक्स्तम्भे विहितानेकप्रबन्धस्यापि कवेः काव्य अनुदयस्य दर्शनात्। कश्चित् कविः वर्तते, सः विहितानेकप्रबन्धः, अनेकान् प्रबन्धान् रचयामास। अतः तस्य प्रतिभा सर्वलोक अनुभूता। सोऽपि कविः यदि प्रतिवादिना मन्त्रप्रयोगादिना स्तम्भितवाक् भवति, तस्य वाक्स्तम्भः क्रियते प्रतिवादिना मन्त्र औषधादिभिः, यावत्पर्यन्तं तस्य मन्त्रस्य प्रभावः तस्मिन् कवौ तावत्पर्यन्तं सः रचनां कर्तुं न पारयति, काव्यरचनां कर्तुं समर्थो न भवति। तत्र किं वक्तव्यं? तत्र व्युत्पत्त्यभ्यासौ नस्तः इति वक्तव्यं वा, अदृष्टं नास्ति इति वक्तव्यं वा, कारणं नास्ति अतः कार्यं नोत्पन्नं, प्रतिभोत्पत्तिर्न जाता इति वक्तव्यं वा, किं वक्तव्यम्? अस्तु, तस्य व्युत्पत्त्यभ्यासौ नष्टौ, तस्य अदृष्टं नष्टम् इति उच्यते चेत् यदा मन्त्रप्रभावः नश्यति तदा पुनः सः काव्यं कर्तुं प्रारभते। पुनः अदृष्टोत्पत्तिः व्युत्पत्त्यभ्यासोत्पत्तिः इति वक्तव्यं वा? न। एतदपेक्षया किं वक्तव्यं? प्रतिबन्धकं यत् प्रतिबन्धकीभूतः मन्त्रः, मन्त्रप्रभावो वा, सः यावत् वर्तते तावत्पर्यन्तं प्रतिबन्धकाभावः नास्ति, कारणं नास्ति। प्रतिबन्धकाभावः कारणम्। अतः कारणाभावादेव प्रतिबन्धकाभावरूपकारणाभावात्, प्रतिबन्धकसत्त्वेन प्रतिबन्धकाभावरूपकारणाभावात् तत्र कार्यानुत्पत्तिः इति शक्त्यादि त्रयहेतुतावादिनां शक्तिमात्रस्य हेतुतावादिनाम् उभयेषामपि मते इदं तुल्यम् इत्यतः समाप्नोति। इतः परं
अत्रापि यदि कश्चित् भवतां प्रष्टव्यांशः अस्ति चेत् सूचयन्तु, यथा पूर्वं सूच्यते। अत्र ध्येयः विषयः कः इत्यत्र प्रतिभात्वं जातिः वा न वा इति एकः विषयः। प्रतिभात्वस्य जातित्वं ग्रन्थकारेण काव्यकारणतावच्छेदकतया स्वीक्रियते। प्रतिभात्वं च जातिर्वा अखण्डोपाधिर्वा इत्यत्रापि विचारः मया प्रस्तुतः। तत्र कालिदासप्रभवत्वादिना प्रतिभात्वस्य साङ्कर्यात् तस्य जातित्वं न सम्भवति इति विषयः। ततः परं प्रतिभा का इत्यत्र ग्रन्थकारेण किमुक्तं, काव्यघटनानुकूलशब्दार्थोपस्थितिः इत्युक्तम्। इयञ्च उपस्थितिः न नैयायिकेषु प्रसिद्धा स्मृतिरूपा उपस्थितिः, किन्तु स्फूर्तिरूपा। को हेतुः? उपस्थितिशब्देन स्मृतिः कुतः धर्तुं न शक्यते इत्यत्र किं कारणमुक्तं? यदि प्रतिभा स्मृतिरूपा तर्हि स्मृतेः अनुभूतपदार्थानामेव विषयीकरणात् काव्यरूपस्य अर्थस्य, काव्यपदार्थस्य नूतनत्वं न स्यात्। अतः इयं प्रतिभा नूतनार्थ विषयिणी न स्मृतिरूपा किन्तु स्फूर्तिरूपा। अतः उपस्थितिशब्दः अत्र स्फूर्तिरूपः इति अङ्गीकरणीयं। किञ्च प्रतिभात्वं न काव्यघटनानुकूलशब्दार्थोपस्थितित्वं प्रतिभात्वम् इति न वक्तव्यं। प्रतिभायाः परिचयार्थम् इदमुच्यते, प्रतिभायाः स्वरूपम् इदमेव इति न। अतः प्रतिभाकार्यं यत् काव्यं, कार्यस्य कारणशरीरे प्रवेशः नोचितः। काव्यघटनानुकूलशब्दार्थोपस्थितिः इति उक्तं। अतः काव्यस्य कार्यस्य प्रतिभाशरीरे, कारणशरीरे प्रवेशः नोचितः। अतः प्रतिभायाः परिचयार्थं ग्रन्थकारेण काव्यघटनानुकूला शब्दार्थोपस्थितिः प्रतिभा इत्युक्तं। प्रतिभायाः लक्षणं, प्रतिभायाः शरीरं तु प्रतिभात्वजातिमत्वम् अथवा प्रतिभात्वरूपखण्डोपाधिमत्वम् इत्येव वक्तव्यम्। इमां च प्रतिभां प्रति कुत्रचित् अदृष्टं कारणं, कुत्रचित् व्युत्पत्त्यभ्यासौ कारणं। तत्र युक्तिः प्रदर्शितं। केवलस्य अदृष्टस्य कारणतायां को दोषः, केवलयोर्व्युत्पत्त्यभ्यासयोः कारणतायां को दोषः इति। प्रतिभा यदि जन्यते तर्हि कार्यतावच्छेदकं न प्रतिभात्वम् इत्युक्तं। प्रतिभा यदि जनिका, काव्यजनिका, तर्हि कारणतावच्छेदकं प्रतिभात्वमपि सम्भवति, प्रतिभागतं वैजात्यमपि सम्भवति इत्ययं विषयः अपि उक्तः। एतावानेव अंशः अत्र वर्तते। अस्तु, इतः परं काव्यभेदवर्णनं वर्तते। ग्रन्थकारः काव्यं चतुर्धा विभभाज उत्तमोत्तमं काव्यम् इति। व्यङ्ग्यार्थस्य प्राधान्येन चमत्कारित्वे उत्तमोत्तमं काव्यं, तस्यैव व्यङ्ग्यार्थस्य अप्राधान्ये अपि चमत्कारित्वे उत्तमकाव्यं, वाच्यार्थस्य प्राधान्येन चमत्कारित्वे मध्यमं काव्यं, वाचकस्यैव प्राधान्येन चमत्कारित्वे अधमं काव्यम् इति चतुर्धा विभागः काव्यस्य कृतः। प्रतिबन्धके हेतुः असूया प्रतिपक्षिणः। अत्र न अघौघः कवेः कश्चन सत्यं। कवौ तु कोऽपि पापविशेषः तदा नास्ति। एवं पापविशेषशब्दः उपलक्षणार्थः, एवं सत्यं। प्रतिबन्धता यः प्रतिवादिना मणिमन्त्रादिभिः कवेः वाक्स्तम्भः क्रियते, तत्र कवौ वराके कोऽपि पापविशेषः नास्ति, सत्यं। परन्तु तादृश प्रतिबन्धकसम्बन्धस्तु अस्ति, मन्त्रसम्बन्धः अस्ति। कुत्रचित् पापविशेषः अदृष्टं, कुत्रचित् मन्त्रप्रभावः अदृष्टं। किमपि अदृष्टं प्रतिबन्धकं वर्तते तत्र। इदानीं मम्मटभट्टैः प्राचीनैः इतरैरपि आलङ्कारिकैः काव्यस्य त्रेधा एव विभागः कृतः। उभयोर्विभागयोः मध्ये कतरो विभागश्रेयान् इत्ययं विषयः ग्रन्थकारः एव अनन्तरं निरूपयिष्यति। अतः काव्यस्य त्रेधा विभागः उचितो वा चतुर्धा विभागो उचितो वा इत्ययं विषयः इदानीं
त्यज्यते यतः ग्रन्थकारः स्वयम् अग्रे निरूपयिष्यति। ग्रन्थपङ्क्तिम् आधारीकृत्य तं विषयं पश्यामः। तच्च उत्तमोत्तम उत्तम मध्यम अधमभेदात् चतुर्धा। तच्च काव्यं चतुर्धा चतुर्विधम् इत्यर्थः। प्रथमं भेदम् इदानीं लक्षयति ग्रन्थकारः। शब्दार्थौ यत्र गुणीभावितात्मानौ कमप्यर्थम् अभिव्यङ्क्तस्तदाद्यम् इति मूलम्। शब्दार्थौ यत्र कमप्यर्थम् अभिव्यङ्क्तः तत् इत्यतावत्पर्यन्तं लक्षणांशः आद्यम् इति लक्ष्यम्। उत्तमोत्तमकाव्यम्। अत्र कोऽर्थः? शब्दार्थौ यत्र इत्यत्र त्रल् प्रत्ययार्थः। सप्तम्यर्थः कः? घटकत्वं। यत्काव्यघटकीभूतशब्दार्थौ। शब्दार्थपदौ अत्र न स्वार्थसमर्पकौ किन्तु लाक्षणिकौ। शब्दार्थौ इति पदेन शब्दार्थजन्यचमत्कृतिः उच्यते। इदं सम्यक् अवधीयताम्। शब्दार्थौ गुणीभावितात्मानौ कमप्यर्थम् अभिव्यङ्क्तः। कमपि इदानीं पुनः वक्ष्यामि। शब्दार्थौ इति शब्दस्य शब्दार्थचमत्कृतिः इत्यर्थः कुतः स्वीकरणीयः इति वक्ष्यामि। कमपि अर्थं किं शब्दोत्तर अपिशब्देन वैलक्षण्यमुच्यते इति पूर्वमेव उक्तं। स्मृतापि भवतु कापि कादम्बिनी इत्यत्र उक्तं। कमपि इति शब्देन अतिरमणीयं चमत्कारपर्यवसानभूमिभूतः अर्थः इति उच्यते। कमपि अर्थं तादृशम् अतिरमणीयम् अर्थम् अभिव्यङ्क्तः इति उभयोः सहभावः उच्यते। अभिव्यङ्क्तः इति द्विवचनेन। यत्र यद्यपि कुत्रचित् शब्दस्यैव तादृश अतिरमणीय अर्थव्यञ्जकत्वं ध्वनिभूतार्थव्यञ्जकत्वं शब्दस्यैव कुत्रचित् पुनः अर्थस्यैव, परन्तु शब्दस्य व्यञ्जकत्वेपि अर्थस्य व्यङ्ग्यार्थव्यञ्जने सहकारित्वं नापलप्यते। तथैव अर्थस्य प्राधान्येन ध्वन्यर्थव्यञ्जकत्वे अपि शब्दस्य तादृशार्थव्यञ्जने सहकारित्वं सहभावः न हीयते। अतः उभयोः वस्तुतः व्यञ्जकत्वम् अस्ति इति ज्ञापयितुं द्विवचनम् इति उच्यते। तत् ध्वनिकारिका व्याख्यानावसरे एव उच्यते। तद् अत्रापि स्मर्तव्यं। कमप्यर्थम् अभिव्यङ्क्तः गुणीभावितात्मानौ। गुणीभावित निष्प्रत्ययः वर्तते। अतः प्रेरयित्री अत्र व्यञ्जना। व्यञ्जनया गुणीभावितत्वं गुणीभावनं गुणीभूतत्वं शब्दार्थयोः गुणीभावनं व्यञ्जनया क्रियते। अस्तु। गुणीभावितात्मानौ अत्र शब्दार्थचमत्कृतिः यत्र व्यङ्ग्यचमत्कृतिं प्रति गुणीभूता तत्र उत्तमोत्तमं काव्यम् इति वस्तुतः अस्य लक्षणवाक्यस्य भावः। शब्दार्थचमत्कृतिः व्यङ्ग्यचमत्कृतिं प्रति अभिव्यक्तशब्देन व्यङ्ग्यार्थः गृह्यते। कमप्यर्थम् अभिव्यङ्क्तः इत्युक्तम्। अनेन अतिरमणीयस्य अर्थस्य व्यङ्ग्यत्वं सूचितं। कमप्यर्थम् अभिव्यङ्क्तः तर्हि व्यञ्जनकर्मत्वं तस्य अर्थस्य। व्यङ्ग्यः यः अर्थः तादृश अर्थं प्रति गुणीभूतत्वं वाक्यसमभिव्याहारबलात् लभ्यते। वस्तुतः ग्रन्थकारेण कं प्रति गुणीभूतत्वम् इति शब्दतः नोक्तं। शब्दार्थौ यत्र गुणीभावितात्मानौ कमप्यर्थम् अभिव्यङ्क्तः इत्येव उक्तं। कं प्रति गुणीभूतत्वं कं प्रति गुणीभावः शब्दार्थयोः इति नोक्तं। परन्तु वाक्यसमभिव्याहारबलादेव इदं लभ्यते यत् कमप्यर्थम् अभिव्यङ्क्तः इत्यत्र अभिव्यञ्जनकर्मभूतः यः अर्थः
अभिव्यङ्ग्यः अर्थः तम् अर्थं प्रति गुणीभूतत्वम् इति अर्थतो लभ्यते। तथा च लक्षणं किं? यत् काव्यघटकीभूत शब्दार्थचमत्कृतिः तत्काव्यप्रतिपाद्यव्यङ्ग्यचमत्कृति गुणीभूता तदुत्तमोत्तमं काव्यम् इति। इदानीम् अग्रे ग्रन्थं पश्यामः। कमपि इति चमत्कृतिभूमिं किं शब्दोत्तर अपिशब्देन किं शब्द समभिव्याहृत अपिशब्दः अतिविलक्षणं परमरमणीयम् अर्थं वदति इति पूर्वमुक्तं। कमपि इति चमत्कृतिभूमिभूतम् अर्थम्। चमत्कृति आश्रयभूतम् अर्थम् इत्यर्थः अस्ति। तेन अतिगूढ स्फुटव्यङ्ग्ययोर्निरासः अतिगूढव्यङ्ग्यं स्फुटव्यङ्ग्यम् इति गुणीभूतव्यङ्ग्यभेदेषु अष्टसु इदं द्वयम् अतिगूढव्यङ्ग्यं स्फुटव्यङ्ग्यम् इति। यत्र व्यङ्ग्यम् अतिगूढं भवति तत्र व्यङ्ग्यार्थः अस्ति वा न वा इत्येव सहृदयरपि न प्रतीयते। तत्र अतिगूढव्यङ्ग्यं नाम गुणीभूतव्यङ्ग्यम्। यत्र व्यङ्ग्यम् अत्यन्तस्फुटं भवति व्यङ्ग्यार्थस्य अत्यन्तस्फुटत्वात् असहृदयैरपि वाच्यार्थः इव व्यङ्ग्यार्थोऽपि ज्ञायते। तत्र व्यङ्ग्यस्य अत्यन्तस्फुटत्वात् तादृशः व्यङ्ग्यार्थः चमत्कारं न जनयति, तादृशं चमत्कारं न जनयति इति कृत्वा तस्य गुणीभूतव्यङ्ग्यता। एवम् अतिगूढस्यापि व्यङ्ग्यस्य गूढत्वादेव अर्थः न प्रकाशते। अप्रकाशितश्च अर्थः कथं चमत्कारं प्रयोजयेत्। अतः अतिगूढव्यङ्ग्ये यद्यपि शब्दार्थचमत्कृतिः वाच्यार्थवाचकचमत्कृतिः व्यङ्ग्यार्थचमत्कृतिं प्रति गुणीभवति, तथापि तस्य अर्थस्य वस्तुतः चमत्कारभूमिभूतत्वं नास्ति इति कृत्वा कमपि इति पदेन अतिगूढस्फुटव्यङ्ग्ययोर्निरासः भवति इत्युक्तम्। अपराङ्गवाच्यसिद्ध्यङ्ग्यव्यङ्ग्यस्यापि चमत्कारितया तद्वारणाय गुणीभावितात्मानौ इति स्वापेक्षया व्यङ्ग्यप्राधान्याभिप्रायकम्। गुणीभावितात्मानौ इति तदस्य सार्थक्यम् इदानीं ग्रन्थकारः वदति। शब्दार्थौ कमप्यर्थम् अभिव्यङ्क्तः तदाद्यम् इत्युक्तौ को दोषः? यत्र शब्दार्थौ कमप्यर्थम् अभिव्यङ्क्तः तदाद्यम् इत्युक्तौ को दोषः? कमपि इति कथनेन अतिगूढव्यङ्ग्यस्य निरासो जातः, स्फुटव्यङ्ग्यस्यापि निरासो जातः। परन्तु अपराङ्गव्यङ्ग्य वाच्यसिद्ध्यङ्ग्यव्यङ्ग्य यत्र व्यङ्ग्यं वाच्यसिद्ध्यङ्गं भवति, यत्र व्यङ्ग्यम् अपराङ्गं भवति, तत्रापि अयं व्यङ्ग्यार्थः चमत्कारी भवति, परमरमणीयः भवत्येव। परन्तु तयोः अपराङ्गव्यङ्ग्यस्य वाच्यसिद्ध्यङ्गव्यङ्ग्यस्य च गुणीभूतव्यङ्ग्यत्वम् इति उत्तमकाव्यत्वमेव इष्टं। परन्तु उत्तमोत्तमकाव्यस्य लक्षणं तत्र गच्छति यदि गुणीभावितात्मानो इति नोच्यते चेत्। अतः तत्र अतिव्याप्तिः न स्यात् लक्षणस्य, उत्तमोत्तमकाव्यलक्षणस्य। उत्तमकाव्ये अतिव्याप्तिः मा भूत् इति अतिव्याप्तिवारणाय गुणीभावितात्मानौ इति दलं दत्तम्। इदानीम् अपराङ्गव्यङ्ग्ये यथा पुनः उदाहरणमुच्यते चेत् महान् समयः गच्छति। अयं सरशनोत्कर्षी पीनस्तनविमर्दनः नाभ्यूरुजघनस्पर्शी नीविविस्रंसनः करः इति अपराङ्ग उदाहरणं। तत्र शृङ्गारस्य करुणं प्रति अङ्गत्वम् उच्यते। तत्र शृङ्गारोऽपि रमणीयः चमत्कारी अर्थः, परन्तु सः करुणं प्रति अङ्गभूतः भवति। अतः शृङ्गारापेक्षया तत्काव्यं गुणीभूतव्यङ्ग्यम् इति उच्यते। तत्रापि अर्थस्य चमत्कारित्वात्
शब्दार्थो कमप्यर्थम् अभिव्यक्तः अयं सरसनोत्कर्षी इति शब्दः तदर्थश्च शृङ्गाररसरूपम् अर्थम् अभिव्यक्तः अतः शृङ्गाररसरूपस्य अर्थस्य अर्थमादाय तस्य काव्यस्य उत्तमोत्तमकाव्यता स्यात् अतः परन्तु तत्तु नेष्टम् अथ तद्वारणाय करुणरसमादाय तस्य उत्तमोत्तमकाव्यत्वम् अस्तु तदा सः अन्यः विषयः तद्वारणाय गुणीभावितात्मत्वं दत्तं लक्षणे इदानीम् अर्थस्य शृङ्गाररसरूपस्य अर्थस्य गुणीभावितात्मत्वम् अस्ति अतः तस्य करुणरस शब्दार्थं यत्र गुणीभावितात्मानौ करुणरसापेक्षया गुणीभावितत्वम् अस्ति इति कृत्वा इदानीं शब्दार्थं यत्र गुणीभावितात्मानौ कमप्यर्थम् अभिव्यक्तः तदाद्यं स्वापेक्षया व्यङ्ग्यप्राधान्याभिप्रायकम् अस्तु एवम् उच्यते कं प्रति गुणीभूतत्वम् अन्यं प्रति गुणीभूतत्वं व्यङ्ग्यस्यैव परमव्यङ्ग्यस्यैव प्राधान्याभिप्रायकम् इदं विशेषणम् इति ग्रन्थकारेणैव उच्यते इदानीं शृङ्गारस्य स्वापेक्षया करुणरसं प्रति प्राधान्यं नास्ति करुणरसस्यैव शृङ्गारं प्रति प्राधान्यम् अस्ति इति कृत्वा शृङ्गाररसमादाय तस्य काव्यस्य उत्तमोत्तमकाव्यत्वं वक्तुं न शक्यते अतः अपराङ्गव्यङ्ग्ये वाच्यसिद्धङ्ग्यव्यङ्ग्ये च अर्थस्य चमत्कारित्वेपि तयोः गुणीभूतत्वात् तत्र उत्तमोत्तमकाव्यता नास्ति अस्य उदाहरणं शयितासविधेऽप्यनीश्वर सफलीकर्तुमहो मनोरथान् दयितादयिताननाम्बुजं दरमीलन्नयना निरीक्षते इति अस्य श्लोकस्य विवरणं सोमवासरे उच्यते।